ॐ यां मेधां देवगणाः पितरोश्चोपासते तयामाम् अद्य मेधयाग्ने मेधाविनं कुरु। गुरु ब्रह्मा गुरु विष्णु गुरुरेव महेश्वरः गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। सदाशिव समारंभां शंकराचार्य मध्यमाम् अस्मदाचार्य पर्यन्तां वन्दे गुरु परम्पराम्। परम सम्माननीयः व्यासश्री परिवारस्य महामान्याः सदस्याः संपूर्ण विश्वे संस्कृत मातुः प्रचारार्थं प्रसारार्थं विहितव्रताः आचार्याः अद्य अस्माकं व्यासश्री ज्ञानदीप पटले व्यासश्री परिवारस्य इयमेव नवीनदीपशिखा भवेत्। विगत दिनेषु अस्माभिः वैदिक सूक्तानाम् उपरि चर्चा कृता। अद्य संस्कृत दृश्य काव्यस्य एकं प्रसिद्धं काव्यं रूपकं भवति मुद्राराक्षस। विशाखा दत्त महोदयेन रचितमिदं नाटकं, तस्य उपरि चर्चा भविष्यति। झटित्येव अस्माकम् अनुरोधम् अङ्गीकृत्य अस्माभिः सह मिलिताः सन्ति कलस्पर्शी विद्वांसः लब्धप्रति भास्वन्तः अनिल कुमार महोदयः। इमे आचार्याः केन्द्रीय संस्कृत विश्वविद्यालयस्य रघुनाथ कीर्ति परिसरे कार्यरताः सन्ति। यथा आचार्याणां कारयित्री प्रतिभा तथा भावयित्री प्रतिभा सम्यक्तया पाठयितुं सम्यक्तया विचारयितुं इमे समर्थाः स्वयमपि कविपराः काव्यकविता रचना पटवः भवन्ति। अद्य ते मुद्राराक्षसे भारतीय ज्ञान परंपरा इति विषयमुरीकृत्य एव स्वकीयं व्याख्यानम् उपस्थापयिष्यन्ति। आदौ काचित् समस्या जाता एतदर्थम् अद्य प्रायः महान् कालः व्यतीतः, पुनश्च नवीनतया एव लिङ्क् अस्माभिः प्रदत्तम्। अस्तु, तथापि चिन्ता नास्ति। इदानीम् अहम् अनुरोधे अस्माकं प्रशान्त कुमार महोदयः संयोजकाः भवन्ति रायगढ़ विश्वविद्यालयस्य, तैव कार्यक्रमम् अग्रे सारयिष्यन्ति आचार्यः प्रशान्त कुमार महोदयः। नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। अयिमान्याः महर्षि व्यासदेव राष्ट्रीय प्राच्य विद्या गवेषणा केन्द्र पक्षतः समायोजितायाः भारतीय ज्ञान परंपरा इति कार्यक्रमस्य सभापतयः अस्माकं समेषां गुरवः प्रातस्मरणीयाः भारतवर्षे लब्ध प्रतिष्ठारः बहूनां विश्वविद्यालयानां कुलपतिचराः भारतायनं विश्वायनं प्रभृतीनां महाकाव्यानां रचयितारः आचार्यः हरेकृष्ण सत्पथि महोदयाः भवन्तः सर्वे जानन्ति। तेषाम् आशीर्वादेन तेषाम् अनुकम्पया अयं कार्यक्रमः प्रचलति। प्रतिरविवासरं ते अत्र आगच्छन्ति, अस्माकं समेषां कृते आशीर्वचनं प्रयच्छन्ति। इति हेतोः तेषां कार्यक्रमस्य प्रारम्भे अहं स्वागतं करोमि, तेषां चरणकमलयोः नतिततिः विनिवेदयामि। पुनश्च अपरे ये भवन्ति अस्माकम् आचार्याः, ते भवन्ति कविकोकिलाः विद्वत्पल्लजाः आचार्यः प्रमोद चंद्र मिश्र महोदयाः। ते अपि अस्माकं समेषां गुरवः प्रातस्मरणीयाः।
तेषामपि अत्र अहं स्वागतं करोमि, तेषां चरणाभिवन्दनं करोमि। अस्य कार्यक्रमस्य ये भवन्ति समन्वयकाः, वस्तुतः ते भवन्ति छात्रवत्सलाः। छात्राणां कथम् उपकारः भविष्यति एतत् सर्वं मनसि निधाय नूतनं विषयम् आनीय अत्र उपस्थापयन्ति इति हेतोः तेषामपि अत्र अहं स्वागतं व्याहरामि। महदिदं सौभाग्यम् अद्य अस्माभिः सह आधारपुरुषरूपेण ये संयोजिताः सन्ति उत्तराखण्डतः, तत्र केन्द्रीय संस्कृत विश्वविद्यालयस्य साहित्य विभागस्य वरिष्ठाः आचार्याः अनिल कुमार महोदयाः अद्य अस्माकम् आमन्त्रणं स्वीकृत्य अत्र उपस्थिताः सन्ति। अद्य तेषाम् आलोच्य विषयः वर्तते मुद्राराक्षसे भारतीय ज्ञानपरम्परा। यथा भवन्तः सर्वे श्रुतवन्तः, इतः पूर्वं वैदिकविषयम् आधारीकृत्य अस्माकं चर्चा प्रचलिता आसीत्। इदानीं साहित्यशास्त्रे वा तत्र नाटके कथं भारतीय परंपरा ज्ञानपरंपरा विद्यते अस्मिन् विषये आलोचना भविष्यति इति हेतोः महोदयानाम् अत्र अहं स्वागतं करोमि, तेषाम् अभिवन्दनं करोमि। यतोहि अद्य अस्माकं लिङ्क् तत्र काचित् असुविधा सञ्जाता इति हेतोः मन्ये अस्माकं सभापतयः गुरवः अत्र समुपस्थिताः न सन्ति। वयं साक्षात् विषये प्रवेशं कुर्मः, यतोहि समयः सञ्जातः। इदानीम् अहम् अनुरुन्धे अस्माकम् आधारपुरुषान् आचार्यान् अनिल कुमार महोदयान् ते भवन्तः भवतां विषयम् उपस्थापयन्तु इति। आचार्य। महर्षि व्यासदेव राष्ट्रीय प्राच्य विद्या गवेषणा केन्द्रेण व्यासायन ट्रस्ट परिचालितेन इयं व्यासश्री शतदीप ज्ञान व्याख्यानमाला आयोजिता। तस्यां व्याख्यानमालायां तृतीयं पुष्पमिदं प्रवर्तते। तत्र भारतीय ज्ञान परंपराम् अनुसृत्य व्याख्यानम् अद्य प्रवर्तते। तत्र अस्माकं सभापतयः मान्याः आचार्याः हरे कृष्ण सत्पति महोदयाः सन्ति। तान् अहं सादरं प्रणमामि। एवमेव अस्माकम् आचार्याः ये उपस्थिताः सन्ति प्रमोद चंद्र मिश्र महोदयाः, तान् अहं सादरं नौमि। अस्य कार्यक्रमस्य समन्वयक रूपेण विद्यमानाः सन्ति डॉक्टर बुद्धेश्वर षडङ्गी महोदयाः। तेषामेव आज्ञया साक्षात् उपस्थितोऽस्मि अहं। तेषां निर्देशः, तेषां स्नेहः एवं भूतः वर्तते। यदापि ते आज्ञापयन्ति तदा अहमहमिकया तत्र साक्षात् उपस्थितौ भवामि। एतादृशाः आचार्याः अस्माकं सन्ति, तान् अहं सादरं नमामि। अस्माकं संयोजकाः आचार्याः प्रशांत कुमार महला महोदयाः, तान् सादरं नमामि। एवं सम्प्रति साक्षात् विषयं प्रति गच्छामि च। ये अन्ये समुपस्थिताः सन्ति तान् अपि सादरं नौमि। आचार्याः ये अस्माकं सन्ति समन्वयकाः, तेषां रात्रिकाले दूरवाणी समागता आसीत् यत् तत्र दृश्यकाव्यं स्वीकृत्य भारतीय ज्ञान परंपरा कीदृशी वर्तते मुद्रा राक्षसे तत् विषयम् अवलम्ब्य किञ्चित् वक्तव्यम् अस्ति। अतः तमेव विषयम् आधारीकृत्य सम्प्रति किञ्चित् ब्रूमि। आचार्याः संस्कृत साहित्यस्य नेका विधाः नाट्यस्य काव्यस्य च दृश्यन्ते। तत्र दृश्यकाव्ये रूपकाणाम् उपरूपकाणां च विद्यते एका विस्तृत परंपरा। काव्येषु नाटकं रम्यं, नाटकान्तं कवित्वम् एवं भूतैः कथनैः
नाटकस्य महत्त्वं स्वतः एव सिद्ध्यति। नाट्य परम्पराम् आश्रित्य अधुना पर्यन्तं विविध विषयान् स्वीकृत्य नाटकानि रचितानि दृश्यन्ते। तत्र मुद्रा राक्षस नाटकं प्राचीन परम्परायां राजनैतिक पक्षम् आधारीकृत्य अखण्ड राष्ट्रस्य परिकल्पनाम् अनुसृत्य विशाखदत्तेन विरचितम्। अनेन न केवलं राजनीतिशास्त्रस्य अपितु अर्थशास्त्र, गणित, नाट्यशास्त्र, ज्योतिष, दर्शन, न्याय, बौद्ध, जैन, व्याकरण, नीतिशास्त्राणामपि अध्ययनं कृतम् आसीत्। समीक्षकाः विशाखदत्तस्य कालः चन्द्रगुप्त द्वितीयस्य काले चतुर्थशताब्दीम् अङ्गीकुर्वन्ति, यस्मिन् विषये भरतवाक्ये पार्थिवश्चन्द्रगुप्तः, तत्रैव वाराहावतारस्य उल्लेखः, मलेच्छैरुद्वेज्यमाना शैलेन्द्रात् इति तृतीयंके, कोलूतश्चित्रवर्मा इति द्वितीयंके, तीर्त्वा सप्तमुखानि मेहरौली स्तंभस्य प्रथम पद्यम् एवं प्रमाणानि आचार्यैः उपस्थापितानि। मुद्रा राक्षस्य रचना 7 अंकेषु विद्यते, यत्र चाणक्यः नन्दवंशस्य विनाशं कृत्वा तत्र चन्द्रगुप्तस्य राक्षसाभिधेयम् आमात्यं निश्चिनोति। अत्र चाणक्यस्य राजनैतिक विषये विविधाः नीतयः कविना प्रदर्शिताः सन्ति। कथं सो चन्द्रगुप्तस्य पक्षे राक्षसं यः शत्रुपक्षे विद्यते तम् आनयति। यतो हि स राजनीतिज्ञः, प्रशासने कुशलः, स्वामी भक्तः, विद्वान् च अस्ति। अतः चाणक्येन स्वविवेकेन विविधैः प्रपञ्चैः स्वपक्षे स आनीतः। मलयकेतोः पितुः विशिकन्यया हन्ति। चन्दनदासः राक्षसकुलं स्वगृहे स्थापयति, अतः तं दण्डयितुम् अभिनयति। मलयकेतुं स्वगुप्तचरेण अन्यथा कर्तुं प्रेरयति। मलयकेतु राक्षसयोः मतभेदम् उत्पादयति। राक्षसस्य मुद्रां स्वीकृत्य तया पत्रमुद्राङ्कितं कृत्वा स्वशत्रून् मलयकेतोः मित्राणि च तेनैव माध्यमेन विनाशयति। चन्द्रगुप्तयोः कृत्रिमं भेदं प्रदर्श्य राक्षसं चन्द्रगुप्तं प्रति आक्रमयितुं प्रेरयति। मित्रं रक्षयितुं चन्द्रगुप्तस्य आमात्यपदं स्वीकर्तुं राक्षसम् आनयति। एवं भूतः स चाणक्यः अस्य नाटकस्य नायकः विद्यते। एवं सामान्य रूपेण अस्य नाटकस्य वस्तु विन्यासो मया कृतः। सम्प्रति भारतीय ज्ञान परंपरायाः विषये चर्चां कुर्मः। भारतीय ज्ञान परंपरा भारत सर्वकारस्य शिक्षा मंत्रालयस्य एकः निकायः विद्यते, यस्य स्थापना अक्टोबर मासे 2020 तमे वर्षे संजाता। यस्याः मुख्यालयः AICTE नवदेहली मध्ये वर्तते। अस्याः मुख्यम् उद्देश्यं भारतस्य या प्राचीन शिक्षा प्रणाली आसीत् तस्याः कथमपि पुनः अस्माकं समाजे क्रियान्वयनं भवेत् एवं कृतम्। अत्र न केवलं प्राचीन शिक्षा प्रणाली मध्ये ये विषयाः आसन् ते एव बोधनीयाः, अपितु आधुनिक विषयैः सह कथं तेषां समन्वयः भवितुं शक्नोति, कथं प्राचीन ग्रन्थेष्वपि आधुनिका विषयाः सन्ति, अन्तर्विषयकम् अध्ययनं कथं भवेत् इत्येषां विषयाणामपि चर्चा विद्यते। राष्ट्रीय शिक्षा नीतिः भारतीय ज्ञान परंपरायाः विषये वदति यत् प्रत्येकं पाठ्यक्रमे भारतीय ज्ञान परंपरायाः समावेशः स्यादेव।
विश्वविद्यालयानुदान आयोगेन निर्देशः प्रदत्तः यत् प्रत्येकं छात्रस्य पाठ्यक्रमे 5% IKS इंडियन नॉलेज सिस्टम अर्थात भारतीय ज्ञान परंपरा इत्यस्य समावेशः आवश्यकः। 25-द्विसहस्रतमे तम पर्यन्तं 15 लक्ष परिमिताः प्राध्यापकाः प्रशिक्षिताः सन्तु इति सर्वकारस्य लक्ष्यं विद्यते। तत्र मुख्यरूपेण ये विषयाः सन्ति तेषु वैदिक गणित, अर्थशास्त्र, भारतीय खगोल विज्ञान, योग, ध्यान, आयुर्वेद, विज्ञान, प्रौद्योगिकी, स्वास्थ्य, कल्याण, मनोविज्ञान, संज्ञान, भाषा विज्ञान, ध्वनि विज्ञान, ज्ञान मीमांसा, भाषा प्रौद्योगिकी, प्रबंध, प्रशासन, कला, साहित्य, संस्कृति, सौंदर्य शास्त्र, लोक कथा, शिक्षा, भारतीय शास्त्रीय संगीत, नाटक, प्राकृतिक चिकित्सा, भारतीय पारंपरिक ज्ञानस्य आधारः इति विषयाः समावेशिताः सन्ति तत्र भारतीय ज्ञान परंपरायाम्। एवं सामान्य रूपेण भारतीय ज्ञान प्रणाली विषये चर्चा कृता। वस्तुतः भारतीय ज्ञान प्रणाली अस्माकं देशे या गुरुकुल प्रणाली आसीत् तत्र अध्ययनस्य यथा क्रमः आसीत्, जीवनचर्या यथा आसीत्, विचारा यथा आसन्, संस्कृति यथा विद्यते स्म, तेषां सर्वेषां विषयाणां पुनः अधीति बोधाचरण प्रचारण द्वारा समाजे समुपस्थापनं विद्यते, येन सर्वांगीण ज्ञानस्य विस्तारो भवेत्। अपि च आधुनिक दृशा तत्र चिन्तनं स्यात्। प्राचीन ग्रन्थेषु यत् ज्ञानं विद्यते तस्य संरक्षणमपि स्यात्, येन भारतं पुनः विश्वगुरुरूपेण भवेत्। आचार्य चाणक्येन अर्थशास्त्रस्य रचना कृता। तेन तत्र राज्य व्यवस्था कथं सुदृढ़ा भवति तदुपरि विस्तरेण विचारः कृतः। तत्र प्रथमाध्याये आन्वीक्षिकी, त्रयीवार्ता, दण्डनीतयः, आमात्यस्य गुप्तचरस्य नियुक्तिः, स्वदेशे कृत्याकृत्य विचारः, शत्रूणां स्वपक्षे समुपस्थापनं, राज्ञः कर्तव्यानि च निर्दिष्टानि। मंत्रयुद्धस्यापि अर्थशास्त्रे वर्णनम् आयाति। यतो हि कौटिल्य मते चतस्र एव विद्या इति कौटिल्यः ताभिर्धर्मार्थो यद् विद्या तद् विद्यानां विद्यात्वम् एवम् उक्तमस्ति। मंत्राधिकारे कथं कः नियन्त्रणीयः इत्यस्मिन् विषये विचारः कृतः। एतेषां विषयाणां प्रभावः मुद्रा राक्षसे दृश्यते। सम्प्रति मुद्रा राक्षसस्य विषये चर्चां कुर्मः। क्षण निमेषः। मुद्रा राक्षसे एकस्मिन् पक्षे राक्षसः मलयकेतुः चन्दनदासः अन्ये च राजानः, द्वितीये पक्षे स्वगुप्तचरैः सह चाणक्यः स सर्वदा स्वविवेकेन कूटनीत्या कार्यं करोति। स वदति एका केवलम् अर्थसाधन विधौ सेनासतेभ्योऽधिका नन्दोन्मूलन दृष्ट वीर्य महिमा बुद्धिस्तुमा गान्मम। अर्थात मम बुद्धि मया सह भवतु। अन्यत्र या सेना वर्तते, ये च गुप्तचराः सन्ति, ये च शत्रवः सन्ति, ते भवन्तु, परं च मम बुद्धि मया सह एव भवतु। एवं स चिन्तयति। अतः तेन चिन्तनेन एव सर्वदा स अग्रे गच्छति। शिशुपालवधेऽपि माघो एवमेव संकेतयति। बुद्धिशस्त्रः प्रत्यङ्गो घनसंवृतिकञ्चुकः चारे क्षणो दूतमुखः पुरुषः कोऽपि पार्थिवः। चाणक्यस्य बुद्धिरेव शस्त्रं शास्त्रं च प्रतीयते। राजनीतेः
मुख्यम अंगम चिंतनमेव विद्यते। तेन स्वल्प कार्यमपि विस्तरेण कर्तुं शक्नोति, विस्तृत कार्यमपि च लघुं कार्यं कर्तुं शक्नोति। परं च चाञ्चल्यं यदि भवति तदा मनसि कष्टम् अनुभूयते। एवं चिन्तयति राक्षसः। कार्यापेक्षमादौ तनुमपि रचयेस्तस्य विस्तारमिच्छन् बीजानां गर्भितानां फलमति गहनं गूढमुद्भेदयैश्च कुर्वन् बुद्ध्या प्रसृतमपि पुनः संहरन् कार्यजातं कर्ता वा नाटकानाम् इमम् अनुभवति क्लेशमस्मद्विधो वा। यद्यपि सः राक्षसः कार्यकुशलः, राजनीतिदक्षः, सामाजिकश्च अन्येपि ये गुणाः आमत्ये भवन्ति तेपि तत्र सन्ति। अत्र न केवलं राजनीतिक नाटके संगारस्य अभावो दर्शितः, अपितु राजनीतेर् विषयोऽपि संकेतितः। सम्प्रति यथा प्रचलति तत्र धैर्येण विचिन्त्य, अर्थात यथा अस्माकं देशे सम्प्रति प्रचलति तस्याम् अवस्थायां धैर्येण विचिन्त्य कार्यं करणीयं भवति। यथा अस्माकं प्रधानमन्त्री महोदयाः कुर्वन्तः सन्ति। चाणक्यः स्वयमेव वदति, अप्राज्ञेन च कातरेण च गुणः स्याद् सानुरागेण कः, प्रज्ञा विक्रमशालिनोऽपि हि भवेत् किं भक्तिहीनात् फलम्। प्रज्ञा विक्रम भक्तयः समुदिताः येषां गुणा भूतये ते भृत्याः द्रुपतेः कलत्रमितरे संपत्सु चापत्सु च। अर्थात यत्र प्रज्ञा विक्रम भक्तयः भवन्ति तथा भूताः अमात्याः नूनं भवेयुः राज्ञः पार्श्वे। अतः स राक्षसं सर्वदा स्वपक्षे कर्तुम् इच्छति, तदर्थं निरन्तरं प्रयतते च। चाणक्यः सर्वाणि कार्याणि तमुद्दिश्य एव चाणक्यस्य सर्वाणि कार्याणि तमुद्दिश्य एव जातानि। यथा तत्र लिखितमस्ति, अनुगृहीते राक्षसे किम् उत्खातं नन्दवंशस्य, किं वा स्थैर्यम् उत्पादितं चन्द्रगुप्त लक्ष्म्याः। अहो राक्षस्य नन्दवंशे निरतिशयो भक्ति गुणः, स खलु कस्मिंश्चिदपि जीवति नन्दान्वयावयवे वृषलस्य साचिव्यं ग्राहीतुं न शक्यते। तदभियोगं प्रति निरुद्योगोऽस्माभिरवस्थापयितुं शक्य इति अनयेव बुद्ध्या तपोवनगतोऽपि घातितस्तपस्वी नन्दवंशीयः स्वार्थसिद्धिः यावत् असौ मलीयकेतुम् अंगीकृत्य अस्मद् उच्छेदाय विपुलतरं प्रयत्नम् उपदर्शयत्येव। अतः एव अस्माकं तत्संगे प्रयत्नः कथम् असौ वृषलस्य साचिव्य ग्रहणेन सानुग्रह स्यादिति। एवं तस्य राक्षसस्य विषये चाणक्यस्य विचाराः सन्ति। राजनीतेर अयमेव विचारः प्रमुखो भवति, कथं राज्यस्य सुरक्षा स्यात्। राज्यं रक्षितुं समर्थ जन यदि शत्रुपक्षेऽपि भवति स कथं स्वपक्षे आनीयः स्थापनीयः स्यात्। इदमेव चिन्तनम् आवश्यकं भवति। कूटनीतेः निदर्शनम् एवमेव यथा तत्र वर्तते, नियुक्ताश्च मया स्वपक्ष परपक्षयोः अनुरक्ता पररक्ता जन जिज्ञासया बहुविध देश भाषा वेशाचार संचार वेदिनो नाना व्यंजना प्रणिधियः अन्विष्यते च कुसुमपुरवासिनां नन्दामत्य सुहृदां निपुणतरं प्रचारगतयः तत्तत् कारणम् उत्पाद्य कृतकृत्यताम् आपादिताश्चन्द्र सहोत्थायिनो भद्र भट्ट प्रभृतयः प्रधान पुरुषाः शत्रुप्रयुक्तानां च तीक्ष्ण रसदायिनां प्रतिविधानं प्रति अप्रमादिनः परीक्षित भक्तयः क्षितिप
क्षितिपति प्रत्यासन्नाः नियुक्तास्तत्राप्त पुरुषाः अस्ति चास्माकं सहाध्यायी मित्रं विष्णु सर्वानां ब्राह्मणो स च उशनस्यां दण्डनीत्यां चतुष्षष्ट्यङ्गे शास्त्रे च परम प्रावीण्यम् उपगतः स च मया क्षपणक लिंगधारी नंदवध प्रतिज्ञानन्तरमेव कुसुमपुरम् उपनीयः सर्वदानन्दामत्यैः सह सख्यं गृहीतः विशेषतश्च तस्मिन् राक्षसः समुत्पन्न विस्रम्भः तेनेदानीं महत्प्रयोजनम् अनुष्ठेयं भवति तद एवं असमत्तो न किंचित परिहास्यते वृषल एव केवलं प्रधान प्रकृतिः अस्मासु आरोपित राज्य तंत्रभारः सततम् उदासते अथवा यत् स्वयं अभियोग दुःखैर असाधारणैः अपाकृतं तदेव राज्यं सुखी अत्र न केवलं स्वपक्ष परपक्ष कथनेन कूटनीतेः वर्णनम् अपितु विध देश भाषा वेशाचार संचार वेदिनो इति कथनेन तेषां विषयाणां तीक्ष्ण रस शब्देन रसायन शास्त्रस्य परीक्षित भक्तय इति शब्देन सेवक गुणानां चोषणस्यां शब्देन बृहस्पते विद्यानां ज्योतिषशास्त्रस्य केवलं प्रधान प्रकृतिरिति कथनेन अखंड राज्यस्य सुखी राज्यं कथनेन प्रजापालनस्य संकेतो विद्यते एवमेव शासनम् अर्हतां प्रतिपदध्वं मोहो व्याधि वेद्यानां ये प्रथममात्र कटुकं पश्चात् पथ्यम् उपदिशन्ति अस्मिन् पद्ये अत्र चिकित्साशास्त्रं बौद्धानां मतं जैन मतावलंबिनां मतं निवृत्तो सप्त शकला शोभना तिथिः संपूर्ण चंद्रा पूर्णमासी युष्माकम् उत्तरस्यां दिशो दक्षिणां दिशं प्रस्थितानां दक्षिण द्वारिकं नक्षत्रम् एवं गद्य भागे वर्तते ज्योतिषस्य विषये अपि च पद्येषु कथं वर्तते अस्ताभिमुखे सूरे उदिते संपूर्ण मंडले चंद्रे गमनं बुधस्य लग्ने उदितास्तमिते च केतौ एवमेव एक गुणा भवति तिथि चतुर्गुणं भवति नक्षत्रं चतुष्षष्टि गुणं लग्नं एतत् दृश्यते ज्योतिषतंत्र सिद्धान्ते अत्र कस्यचित् ज्योतिष ग्रन्थस्य अत्र कथनं विद्यते ज्योतिषतंत्र सिद्धान्त इति लग्नं भवति सुलग्नं क्रूर ग्रहं परिहर आशु प्राप्नुहि दीर्घं लाभं चंद्रस्य बलेन गच्छन् अत्र चंद्र यस्य गृहे अर्थात मध्ये केंद्रे भवति तेन कथं लाभ प्राप्यते एवं कथनं विद्यते एवमेवाङ्के क्रूर ग्रह स केतुश्चंद्रम असंपूर्ण मंडलम् इदानीम् अभिभवितुम् इच्छति बलाद् रक्षित्येनं तु बुधयोगः बुधस्य योगेन तत्र साक्षात् रक्षणं भवति एवं कदाचित् चंद्रस्य बुधयोगेन रक्षणं भवितुं शक्नोति क्रूर ग्रह इति राहु इति ज्ञायते अतः अत्र ज्योतिषशास्त्रस्य उल्लेख साक्षात् वर्तते अनेन नाटकस्य साहित्यस्य अपि च ज्योतिषशास्त्रस्य कथम् अस्माभिः अध्ययनं कर्तुं शक्यते ज्ञायते कृषि शास्त्र विषयेपि अत्र उल्लेख आयाति तत्र उल्लिखितम् अस्ति चीयते बालिशस्यापि सत्क्षेत्र पतिता कृषिः न शालेः स्तंभ करिता वक्तुर्गुणम् अपेक्षते
एवं अत्र अर्थात यदि कृषिः अर्थात भूमिः तत्र समीचीना अस्ति तदा तत्र यदि बीजानि गच्छन्ति तदा स्वयमेव ततः निर्गच्छन्ति अर्थात उपरि आयान्ति तत्र कथमपि तत्र बीजानां पतनं भवेत् तेन किमपि कोऽपि प्रभावः तत्र न भवति साक्षात् बीजाः उत्पद्यन्ते एवं तत्र कृषेः महत्वम् अत्र दर्शितं वर्तते एवं साहित्यस्य कृषिशास्त्रस्यापि अत्र समन्वयः अस्माभिः द्रष्टुं शक्यते यथा भारतीय ज्ञान प्रणाली मध्ये तत्र अंतर्विषयकम् अध्ययनं कथं कर्तुं शक्यते तस्मिन् विषये अत्र चर्चा आयाति न्यायशास्त्रस्य विषयेपि अत्र चर्चा भवति तद्विषये अत्र वच्मि साध्ये निश्चितमन्वयेन घटितं बिभ्रत्सपक्षे स्थितिं व्यावृत्तश्च विपक्षितो भवति यत् तत्साधनं सिद्धये तत्साध्यं स्वयमेव तुल्यमुभयो पक्षे विरुद्धं च यत् तस्याङ्गीकरणेन वादिन इव स्यात् स्वामिनो निग्रह अत्र पक्ष सपक्ष विपक्ष व्यावृत्तत्वं विशिष्ट लिंगालिंगिनो ज्ञानम अनुमानम एवं अस्माभिः पठितम् तेन अत्रापि पक्ष सपक्ष विषयाणाम् इति कथनेन अनुमानस्य विषयः संकेतितः असद् हेतुः साध्यस्य सिद्धौ कथम् असमर्थो भवति तदपि अत्र प्रस्तुतं विद्यते राज्ञः मन्त्रिणः समन्वयेन लक्ष्मीः स्वयमेव तत्र समायाति अस्मिन् सन्दर्भे राजनीतेः आदर्शरूपेण पद्यमिदम् अवलोकयितुं शक्यते अत्युत्थिते मन्त्रिणी पार्थिवे च विष्टम्भ्यो पादाउपतिष्ठिते स्त्रीः या स्त्री स्वभावाद् असः भरस्य तयोर्द्वयोरेकतरं जहाति एवं भारतीय ज्ञान परंपरायाः यत् मुख्यम् उद्देश्यम् उक्तम् अस्ति तद्ग्रन्थे अस्मिन् संपूर्णतया लक्ष्यते वर्तमान समये यथा भारते स्थिति विद्यते तस्मिन् काले चाणक्य सदृशस्य राजनेतुः राक्षस सदृशस्य राष्ट्रभक्तस्य मन्त्रिणः चंद्रगुप्त सदृशस्य प्रशासकस्य महती आवश्यकता विद्यते सा सम्प्रति भारते अस्ति अतः वक्तुं शक्यते यत् भारतं कुशल प्रशासकस्य नियन्त्रणे वर्तते भारतस्य रक्षायाः दायित्वं न केवलं प्रशासकानां न च सैनिकानाम् अपितु अस्माकं सर्वेषां विद्यते अस्माकं प्राचीन परंपरायाः प्राचीन ग्रंथानां च पुनः समाजे सा एव धारा प्रवहेत् यया भारतं पुनः विश्वगुरु भवेत् एवं अस्माभिः चिन्तनीयम् अस्माकं ये ग्रंथाः सन्ति प्राचीनाः तेषाम् अस्माभिः अध्ययनम् एवं कर्तव्यं यत् अन्ये विषयाः ये मुख्य विषयाः सन्ति ते तु तत्र भवन्तु परञ्च ये अन्ये विषयाः सन्ति तेषामपि अन्वेषणम् अस्माभिः कर्तव्यं तेन आधारेण तत्र कदाचित् या भारतीय परंपरा वर्तते तस्याः परंपरायाः लक्ष्यस्य पूर्ति भवितुं शक्नोति अर्थात यथा सम्प्रति दर्शितः तत्र कथम् अस्मिन् एव राजनैतिक नाटके कथं न्यायस्य विषयाः निरूपिताः सन्ति कथं ज्योतिषस्य विषयाः निरूपिताः सन्ति एवमेव ऐतिहासिक विषयाः अपि अस्माभिः अन्वेष्टुं शक्यन्ते यानि शास्त्राणि सन्ति तत्रापि यदि अस्माभिः साहित्य शास्त्रस्य एव साक्षात् अध्ययनं क्रियते तत्रापि कथं दर्शनस्य संगतिः वर्तते कथं न्यायस्य संगतिः वर्तते कथं मीमांसकानां संगतिः वर्तते कथं वा तत्र ज्योतिषशास्त्रस्य तत्र संख्या गणने ध्वनि प्रसंगे तत्र आयति ध्वनि भेदानां विषये तत्र कदाचित् ज्योतिषशास्त्रस्य तत्र संकेतः आयाति तथा अस्माभिः यदि ज्ञायते तदा अंतर्विषयकम् अध्ययनं तत्र कर्तुं शक्यते साक्षात् भारतीय ज्ञान प्रणाली सा एव वर्तते यत् ये अस्माकं प्राचीन ग्रन्थाः सन्ति
येषाम् अध्ययनम् अस्माभिः गुरुकुल प्रणाल्या कृतं ते एव ग्रन्थाः वस्तुतः आधुनिक विषयैः सह कथं तेषां ग्रन्थानां समन्वयः भवेत् तेन आधारेण एव यदि अध्ययनं क्रियते तदा तत्र भारतीय ज्ञान प्रणाली इत्यस्याः लक्ष्यस्य पूर्ति भवितुं शक्नोति। अन्ये ये विषयाः सन्ति यतोहि सम्प्रति एवं राष्ट्रीय शिक्षा नीतौ एवं विषयाः दत्ताः सन्ति यत्र साक्षात् अन्ये विषयैः सह ये मुख्या विषयाः सन्ति तेषां परस्पर सम्बन्धः कथं भवेत्, आधुनिक विषयैः सह प्राचीन विषयाणां कथं सम्बन्धः भवेत्, एवं अस्माभिः अन्वेषणं कर्तव्यम्, एवं एव अस्माभिः पठनीयं भवति। तेन आधारेण एव कदाचित् तत्र अस्माकं या परंपरा वर्तते, अस्माकं यानि शास्त्राणि सन्ति, अस्माकं यानि काव्यानि सन्ति, नाटकानि वा सन्ति, तेषाम् अन्वयः तत्र साक्षात् अन्यैः ग्रन्थैः सह कर्तुं शक्यते। यथा सामाजिक शास्त्रं विद्यते तत्र मृच्छकटिकस्य साक्षात् योगदानं विद्यते, एवमेव अभिज्ञान शाकुन्तलस्य पंचमाङ्कः यः वर्तते तत्र साक्षात् सामाजिक परिस्थितीनाम् एव वर्णनम् आयाति। एवं यानि नाटकानि सन्ति तत्र साक्षात् कविः अभिधया नैव वदति, कदाचित् कस्मिन् नाटके सामान्य रूपेण कुत्रचित् वदति, परं च साक्षात् तस्य अर्थः साक्षात् अस्माभिः साहित्यिकैः व्यङ्ग्यया एव ज्ञातव्यं भवति। तत्र साक्षात् स यदा कमपि ग्रन्थं लिखति तदा तद्देशः, तत्कालः, तदवस्था एवं साक्षात् तत्र व्यज्यते, कथं तस्मिन् काले समाजस्य स्थितिः आसीत्, तस्मिन् काले तत्र कथं राजनीतिक पक्षाः आसन्, कथं तत्र तद् वातावरणस्य स्थितिः आसीत्, एवं अस्माभिः यदि चिन्त्यते तदा साक्षात् एवं अस्माभिः वक्तुं शक्यते यत् अस्माकं ग्रन्थेषु नूतनाः विषयाः सन्ति। अर्थात प्राचीन ग्रन्थेषु अपि यथा पर्यावरणम् अस्ति, यथा चिकित्सा शास्त्रम् अस्ति, यथा राजनीतिक वर्णनम् अस्ति, साक्षात् अर्थशास्त्रे तथा भूता राजनीतिक विषयाः सन्ति। गुप्तचरस्य कथं निर्माणं कर्तव्यं, तत्र नियुक्ति कथं स्यात्, कथं दुर्गस्य निर्माणं कर्तव्यं, राज्ञः किं लक्षणं, राज्यस्य का परिभाषा, एवं भूतानि लक्षणानि अर्थशास्त्रे यदि अस्माभिः लक्ष्यन्ते तदा साक्षात् कदाचित् शिशुपालवधेन सह, कदाचित् मुद्रा राक्षसेन सह, कदाचित् अन्यानि यानि नाटकानि भवन्ति राजनीतिक विषयकानि तैः सह सम्बन्धः अस्माभिः स्थापितुं शक्यते। एवमेव तत्र ये अन्ये ग्रन्थाः सन्ति यत्र यत्र अन्येषां विषयाणां संकेतः विद्यते तत्र अस्माभिः अध्ययनं कर्तव्यम्। अन्येषु शास्त्रेषु साहित्येतर शास्त्रेषु अपि एवमेव अस्माभिः अध्ययनं कर्तव्यं। तत्र कथं कस्य छन्दसः तत्र समावेशः विद्यते, कदाचित् कस्मिन्नपि प्रसंगे कोऽपि रसः तत्र समायाति। एवमपि तत्र अन्येषु शास्त्रेषु अर्थात् ज्योतिषग्रन्थः ज्योतिषशास्त्रं स्यात् वा न्यायशास्त्रं स्यात्, यथा षड्रसाः भवन्ति तत्र तस्मिन् न्यायशास्त्रे दर्शनशास्त्रे अत्र नवरसाः, तत्र कथं भेदः वा कथं ते लौकिकाः अत्र अलौकिकाः, एवं यदि साक्षात् यानि तत्त्वानि तत्र निरूपितानि सन्ति तानि अत्र कथं केन आधारेण निरूपितानि सन्ति वा केन व्याजेन निरूपितानि सन्ति, यदि एवं अस्माभिः चिन्त्यते तदा साक्षात् अस्माभिः वक्तुं शक्यते यत् अत्र राष्ट्रीय शिक्षा नीतेः संगतिः विद्यते। या भारतीय ज्ञान प्रणाली वर्तते तस्याः संगतिः विद्यते। प्राचीन गुरुकुलेषु साक्षात् एकस्य ग्रन्थस्य आधारेण एव सर्वेषां शास्त्राणां ज्ञानं भवति स्म। कथं भवति, तत्र यदि साक्षात् काव्य प्रकाशः एव पठ्यते तत्र न्यायशास्त्रस्य बौद्धानां, जैनानां, मीमांसकानां,
एवं तेषां शास्त्राणामपि प्रसंगानुसारेण ज्ञानं भवति स्म। एवमेव तत्र रसप्रसंगेन साक्षात् नाट्यशास्त्रस्य ज्ञानमपि भवति स्म। अतः एवं अस्माभिः सर्वाङ्गरूपेण यदि कस्यापि ग्रन्थस्य अध्ययनं क्रियते तेन आधारेण ये विषयाः तत्र समाविशन्ति, बिन्दवः समागच्छन्ति, तेषामपि तत् तेन आधारेण एव तेषां ग्रन्थानामपि यदि अध्ययनं भवति तदा साक्षात् अंतर्विषयकम् अध्ययनं साक्षात् भवति एव। एवमेव वस्तुतः भारतीय शिक्षा प्रणाली या वर्तते IKS इंडियन लॉजी सिस्टम यद् उच्यते तस्य क्रमः वर्तते, अर्थात तेन आधारेण एव अध्ययनं भवति स्म पूर्वं। सम्प्रति अपि या राष्ट्रीय शिक्षा नीति वर्तते तत्रापि एवमेव अंतर्विषयकम् अध्ययनम् उक्तम् अस्ति। तत्र तेन आधारेण एव अस्माभिः अध्ययनं कर्तव्यम्, तदेव तत्र साक्षात् अस्माकं संपूर्णता भविष्यति। यदि एकस्य शास्त्रस्य अध्ययनं साक्षात् अत्र तु साहित्यस्य एव विषयः चर्चितः, तत्र अन्येषां ये विषयाणां या चर्चा वर्तते सा तु गौणरूपेण वर्तते। एवं विचिन्त्य यदि अस्माभिः अध्ययनं क्रियते तदा साक्षात् सर्वांगीण विकासस्य परिकल्पना नैव कर्तुं शक्यते। अतः प्रसंगानुसारेण सर्वेषां ग्रन्थानाम् अध्ययनम् अस्माभिः कर्तव्यम्, तदेव लक्ष्यम् अस्माकं भवतु। सम्प्रति एवमेव तत्र साक्षात् विश्वविद्यालय अनुदान आयोगस्यापि परिकल्पना विद्यते यत् एकः मुख्यः विषयः स्यात्, अन्यः तेन सम्बद्धः अन्यत् शास्त्रं स्यात्, अपि च अन्यस्य तृतीय शास्त्रस्यापि यदि अध्ययनं कर्तुम् इच्छति छात्रः तदापि तस्य समावेशः तत्र कर्तुं शक्यते। एवं सम्प्रति यत् लक्ष्यं वर्तते, सम्प्रति अस्माकं परिसरे रघुनाथ कीर्ति परिसरे, श्रृंगेरी परिसरे तत्र विशिष्टाध्ययन केन्द्रस्य या परिकल्पना वर्तते, तत्र एवमेव तत्र साक्षात् केन्द्रीय विश्वविद्यालयेन परिकल्पना कृता। तत्र शास्त्राणाम् आधिक्येन अध्ययनं भवतु, तत्र आधुनिक विषयाः ये सन्ति तेषामपि स्पर्शमात्रेण समावेशः भवतु। एवं यदि शास्त्राणां गहनम् अध्ययनं क्रियते तदा साक्षात् अस्माकं या भारतीय ज्ञान परंपरा वर्तते तस्याः संरक्षणं नूनमेव भविष्यति। अपि च पुनः भारतं विश्वगुरुरूपेण विख्यातं भविष्यति इति अहं चिन्तये। तत्र मान्यैः सनंगी महोदयैः अहम् आहूतः इत्यस्मिन् विषये साक्षात् भवतां धन्यवादं व्याहरामि। ये संयोजक महोदयाः सन्ति तेषामपि धन्यवादं व्याहरामि। अन्ये ये समुपस्थिताः सन्ति आचार्याः तेषामपि सर्वेषाम् एकतन्त्रेण धन्यवादं करोमि। कुत्रचित् यदि मया अन्यथा उक्तं चेत् तदर्थम् अहं क्षमां याचे इति उक्त्वा विरमामि। सर्वेभ्यो धन्यवादाः। धन्यवादाः आचार्याः। भवन्तः स्वल्पीयसा कालेन सर्वमत्र उपस्थापितवान्। भवन्तः अत्र सर्वम् उपस्थापितवन्तः। तत्र लिटरेचर इज द मिरर ऑफ सोसाइटी इति न्यायेन तत्र समाजस्य कृते किम् अपेक्षितं तत् सर्वं साहित्ये प्रतिफलितं भवति। अस्मिन् प्रसंगे तत्र भवन्तः काव्येषु नाटकं रम्यं, तत्र काव्ये नाटके तत्र रमणीयता तिष्ठति। पुनः तत्र समाजस्य कृते यदा आवश्यकं तत्र तस्मिन् विषये अपि तत्र चर्चा वर्तते। यथा अस्माकम् अद्य विषयः आसीत् तत्र मुद्रा राक्षसे भारतीय ज्ञान परंपरा। तत्र राजनीतिम् आधारीकृत्य अस्य नाटकस्य रचना वर्तते।
तत्र अखण्ड राज्य निर्माणं कथं भविष्यति, राज्य प्रतिष्ठा कथं भविष्यति, एतत् सर्वं मनसि निधाय तत्र नाट्यकारेण इदं नाटकं विरचितम्। अत्र न केवलं राजनीति विषये चर्चा वर्तते, अत्र सर्वाः विद्याः चर्चिताः सन्ति। तत्र 7 अंकाः विलसन्ति। तत्र चाणक्यस्य राजनीतयः अत्र मुख्य प्रतिपाद्य विषयाः वर्तन्ते। तत्र चाणक्य भवति अत्र नायकः। तत्र भारतीय ज्ञान परंपरा नाम भारतीय ज्ञान परंपरा इति यः कार्यक्रमः इदानीं सर्वकारैः गृहीतः, तस्य किं लक्ष्यम् अस्मिन् विषये भवन्तः अत्र उपस्थापितवन्तः। प्राचीन शिक्षा प्रणालेः इदानीं क्रियान्वयनं कथं भवेत्, अपि च आधुनिक विद्यानां तत्र कथं समन्वयः भवेत्, एतद् भवति सर्वकारस्य लक्ष्यम्। तत्र गुरुकुल प्रथा यथा अस्माकं प्राचीन भारते आसीत्, तत्र गुरुकुले छात्राः गत्वा गुरोः समीपे उषित्वा तत्र शास्त्राणाम् अध्ययनं कृतवन्तः। तत्र आचार्य चाणक्यस्य अर्थशास्त्रम् आधारीकृत्य अत्र विषयाः प्रतिपादिताः सन्ति। वयं जानीमः तत्र चाणक्यस्य अर्थशास्त्रे तत्र अमात्य चयनं, तत्र मंत्र रक्षा, राज्यस्य रक्षा कथं भविष्यति, कः राजा भविष्यति, तत्र मन्त्रिणां कः का योग्यता, अस्मिन् विषये सर्वं तत्र विषयाः आलोचिताः सन्ति। तत्र धैर्येण कार्यं कर्तव्यम् इति भवन्तः अत्र उक्तवन्तः। इदानीम् अस्माकं भारतस्य या परिस्थितिः प्रचलति, स्थितिः या वर्तते, तत्र धैर्यस्य आवश्यकता वर्तते। तत्र राज्यस्य सुरक्षा कथं भवेत्, अस्मिन् विषये तत्र आलोचना वर्तते। शत्रुपक्षस्य जनान् कथम् आत्मपक्षे आनीय वशीभूतः करणीय, एतदपि अस्य नाटकस्य तत्र प्रतिपाद्य विषयः अस्ति। जस्तु अस्माकं ज्ञानपरम्परायाः तत्र ज्ञानपरम्परायाम् आवश्यकता वर्तते। स्वपक्ष परपक्ष कूटनीतेः वर्णनं, परन्तु तत्र न केवलं स्वपक्ष परपक्ष कूटनीतेः वर्णनम् अत्र वर्तते, तत्र रसाणाम् अपि वर्णनं वर्तते। तत्र आयुर्वेद शास्त्राणां संकेतः विद्यते, चिकित्सा शास्त्राणां, जैन दर्शनस्य, बौद्ध दर्शनस्य अत्र विषयाः प्रतिपादिताः सन्ति। ज्योतिषशास्त्रस्य अत्र उल्लेखः वर्तते। कृषि शास्त्रस्य अत्र वर्णनं वर्तते। न्यायशास्त्रे यथा तत्र पक्ष सपक्ष विपक्ष इत्यादि तत्र विषयाः भवन्ति, ते सर्वे विषयाः अत्र आलोचिताः सन्ति। तत्र असध्यतु कथं साध्यस्य सिद्ध्यर्थं समर्थ न भवति, अस्मिन् विषये यथा न्यायशास्त्रे प्रतिपादितं वर्तते, अत्रापि तथैव प्रतिपादनं वर्तते। अर्थात भारतीय ज्ञान परंपरा नाम अत्र भारतवर्षे यानि शास्त्राणि सन्ति, शास्त्रान्तरेषु यद् यद् ज्ञानं वर्तते तत् सर्वाणि ज्ञानानि अत्र उपनिबद्धानि सन्ति। इति हेतोः तत्र मुद्राराक्षसे भारतीय ज्ञान परंपरा इयं जा तत्र अयं यः विषयः अत्र तु सार्थकं भवति इत्यत्र नास्ति सन्देहस्य लेशः। भवन्तः स्वल्पीयसा कालेन फलिफलकन्यायेन अत्र सर्वम् अत्र उपस्थापितवन्तः। मन्ये अत्र ये सर्वे गवेषकाः, ये सर्वे मार्गनिर्देशकाः सन्ति, तेषां महान् उपकारः भविष्यति। पुनश्च अत्र अस्मिन् विषये पुनः वयम् अग्रे चर्चां कर्तुं पारयामः, यतोहि इदानीम् अस्माकं समन्वयक महोदयाः मन्ये चिन्तयन्ति अत्र काव्यशास्त्रे अर्थात शास्त्रकाव्ये तत्र भारतीय ज्ञान परंपरा कथं वर्तते अस्मिन् विषये चर्चा भवतु। अस्तु, व्यासश्री परिवार पक्षतः भवतां कृते साधुवादं कृतज्ञतां विनिवेदयामि। अत्र अहं पश्यामि तत्र बहवः विद्वांसः अद्य अत्र संयोजिताः सन्ति। तत्र दैतारी द्विवेदी महोदयाः, डॉक्टर सुनेली देई महोदयाः गंगाधर मेहर विश्वविद्यालयतः, प्रकाश
प्रभाकर त्रिपाठी महोदयः, रंजित कुमार तिवारी महोदयः, डॉक्टर सुनीता बर्मन महोदयः पश्चिमबंगतः, डॉक्टर उत्तम कुमार सिंह महोदयः, ये तु अस्माकम् इतः पूर्वं तत्र लिपि विषये अत्र विषयम् उपस्थापितवन्तः। डॉक्टर प्रकाश चंद्र मिश्र महोदय श्री जगन्नाथ संस्कृत विश्वविद्यालयात्, शिवली चक्रवर्ती महोदयः, डॉक्टर शिवली चक्रवर्ती महोदयः, अस्माकं जीवानः विद्वांसः डॉक्टर सोमनाथ दास महोदयः, डॉक्टर सुधाकर मिश्र महोदयः वैयाकरणः, गतिकृष्ण पाणिग्राही महोदयः झारखंडतः, जीएस चौधरी पाटलिपुत्रतः, तत्र इंद्र कृष्ण कुमार के तत्र केरलतः, नारायणन नम्बोदरी केरलतः, प्रोफेसर चक्रधर बेहरा पण्डिचेरीतः अस्माभिः सह संयोजिताः सन्ति। अस्माकं अत्र शुभेच्छवः पूर्णचंद्र उपाध्याय महोदयः, अस्माकं संस्कृत एक्सप्रेस इति नाम्ना विख्यातः प्रोफेसर सत्यनारायण आचार्य महोदयः, प्रोफेसर प्रभात कुमार महोदयः, असमतः रुणिमा शर्मा महोदयः, शेषदेव परिडा शिष महोदय मोहम्मद, अत्र बहवः विद्वांसः, बहवः शोधछात्राः, बहवः मार्गनिर्देशकाः अत्र उपस्थिताः सन्ति। अद्य ते विषयं श्रुतवन्तः, मन्ये तेषां महान् उपकारः भविष्यति इति हेतोः अत्र उपस्थितेभ्यः सर्वेभ्यः अहं व्यासश्री परिवारपक्षतः साधुवादं कृतज्ञतां विनिवेदयामि। पुनश्च आगामिनि भानुवासरे अस्माकं कः कार्यक्रमः भविष्यति, अस्मिन् विषये यदि काचित् सूचना वर्तते तर्हि इदानीम् अहम् अनुरुन्धे अस्माकं समन्वयकान् ते कृपया अत्र उपस्थापयन्तु। आचार्य। धन्यवादाः। अस्माकं प्रशांत कुमार महला महोदय संयोजक रायगढ़ विश्वविद्यालयस्य, रंजित तिवारी महोदयः, सुधाकर मिश्र, विजय कुमार भास्कर वर्मा विश्वविद्यालयतः एव सन्ति। वस्तुतः अद्य राधा तत्त्वमुररीकृत्य आलोचनम् आसीत्, किन्तु झटित्येव एका समस्या सञ्जाता। तदर्थमेव अस्माभिः प्रार्थिता अनिल कुमार महोदय। सर्वत्रैव यदा कार्यक्रमः क्रियते केचित् सिद्धाः पुरुषाः सदा सर्वदा एव सुरक्षिताः सन्ति। अतः झटित्येव अस्माभिः ये सिद्धाः सन्ति तेषु अन्यतमः अस्माकम् अनिल कुमार महोदयः मया झटित्येव प्रार्थितः ह्यः रात्रौ। भवताम् आज्ञां सर्वदा पालयामि इति अत्र स्नेहभाव तथा अस्ति। अतः कदापि एवं नास्ति, कार्याणि भवन्ति परञ्च यः कार्यक्रमः भवति सः अपि भवेत् एवं विचिन्त्य भवतां स्नेहेन कदाचित् मया किञ्चित् यथामति उक्तं। साक्षात् एवं समयः नैव आसीत् यथा साक्षात् सूक्ष्मतया चिन्तनं भवेत्, तथापि किञ्चित् यथामति मया उपस्थापितम्। अस्तु, न विदुषां तथा भवति। इदानीं पश्यन्तु, मोदी सर्वकारेण एव एतावत् सिद्धाः योग्याः आसन्, ते तु अव्यवहित पूर्वकाले अस्माकं कृते विजयश्री प्रदानं कृतवन्तः। तथैव भवन्तः अपि अद्य अस्माकं कृते एकम् उत्तमं व्याख्यानम् अस्माकं कृते भवन्तः प्रदत्तवन्तः, तेन वयं सन्तुष्टाः। तथैव अस्माकं व्यासश्री परिवारे विद्वांसः सन्ति, यतोहि व्यासश्री पटलमिदं प्रायशः संस्कृत अध्यापकानाम् आचार्याणाम् एव मुख्यस्थली वर्तते। एतादृशः विषयः नास्ति यस्य विषयस्य चर्चा न कृता। एतादृशाः विद्वांसः न सन्ति यस्तावत् यं कमपि विषयम् उल्लेख्य झटित्येव किमपि उपस्थापयितुं समर्थाः भवन्ति। एतदर्थं पुनश्च भवतां कृते धन्यवादं व्याहरामि। अस्तु, आगामिनि भानुवासरे पुनश्च श्रीराधा तत्त्वम् इति विषयम् उल्लेख्य एव व्याख्यानं भविष्यति। अद्य तु न जाने किमर्थं समस्या जाता। वर्षत्रयात् पूर्वमेव या लिङ्क् आसीत्, तां लिङ्क् उपयुज्य एव कार्यं कर्तुम् अहम् ऐच्छम्, किन्तु किमपि जातं मन्ये। बहुवारं मया प्रयत्नः कृतः, परं कथमपि संयुक्तो न जातः। सावित्री महोदया समागताः सन्ति। प्रायशः लिङ्क् प्राब्लम् अहम् अवश्यमेव अनुभवामि।
अस्तु तथापि मातुः कृपा यदा कदापि प्राप्यते, अद्य पुनश्च मातृदिवसः अस्ति किल, मदर्स् डे, तदर्थं मातॄणां समागमनम् अस्माकं कृते महते फलाय स्यात्। अस्तु तर्हि भवतः व्याख्यानम् अत्यन्तम् उत्तमं, पुनश्च संस्कृतक्षेत्रे मार्गदर्शकं च स्यात्, नास्त्यत्र सन्देहस्य अवसरः। मुद्राराक्षसनाटकविषये सर्वे जानन्ति, तत्रापि केन उपायेन एव विजयश्री प्राप्यते, तदर्थं चाणक्यस्य या प्रखरा बुद्धि, सा एव बुद्धि अस्माभिः परिलक्षिता मोदी महोदयानां सविधे। एतदर्थं प्रासंगिकः विषयः अयं, तत्र भवन्तः अपि योद्धारः सन्ति विजयश्री प्रदाने। तर्हि इदानीं धन्यवादस्य कालः समागतः, धन्यवादस्तु प्रदत्त शान्तिमन्त्र उपस्थापनस्य कालः समागतः। मन्ये अस्माकं पण्डा महोदयः अपि लिङ्क् समस्या स्यात्, तदर्थमेव ते नागतवन्तः। गतिकृष्ण महोदयाः सन्ति, आम् महोदय, श्रूयते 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 उच्यतां, शान्तिमन्त्रम् उपस्थापय। आम्। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ स्वस्ति प्रजाभ्यः परिपालयन्तं न्यायेन मार्गेण महिषं गोब्राह्मणेभ्यः शुभमस्तु नित्यं। लोकाः समस्ताः सुखिनो भवन्तु, लोकाः समस्ताः सुखिनो भवन्तु। ॐ देव शान्तिरन्तरिक्षं शान्तिः, पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः, वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्तिः, सर्वं शान्तिः शान्तिरेव शान्तिः, सा मा शान्तिरेधि। ॐ शान्ति शान्ति शान्ति। धन्यवाद। सर्वे अनम्यूट कुर्वन्तु, विश्व कल्याणार्थं प्रार्थना करिष्यामि। सर्वे भारतम जयतु संस्कृतम जयतु भारतम जयतु सर्वेभ्यो नमो नमः।